ओं श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः वरवरद सर्वजनमेव शमोनय स्वाहा। ओं ऐं ह्रीं श्रीं श्रीमात्रे नमः शिवशक्त्यैकरूपिण्यन् ओं नमः शिवाय ओं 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 श्रीगुरुभ्यो नमः मुगिलचल्ल वेणुगोपालदत्तात्रेय नमो ओं गं गं गणपतये नमः ओं गं गणपतये नमः। गणेशगकार सहस्रनाम स्तोत्रम्। अस्य श्रीगणपतिगकारादिसहस्रनाममालामन्त्रस्य दुर्वासा ऋषिः अनुष्टुप्त्यन्तः हे गणपतिर्देवता गं बीजं स्वाहाशक्तिः ग्लौं कीलकं श्रीमहागणपतिप्रसादसिद्ध्यर्थे जपे श्रवणे च विनियोगः। ॐ अङ्गुष्ठाभ्यां नमः, ह्रीं तर्जनीभ्यां नमः, ह्रीं मध्यमाभ्यां नमः, क्रीं मनामिकाभ्यां नमः, ग्लौं कनिष्ठिकाभ्यां नमः, गं करदलकरपुष्टाभ्यां नमः। ओं हृदयाय नमः, ह्रीं सरसे स्वाहा, ह्रीं शिखायै वषट्, क्रीं कवचाय हुं, ग्लौं नेत्रत्रयाय वौषट्, गं हस्त्राय फट्, ओर्भुवस्वरोमिति दिग्बन्धः। ध्यानम् ओङ्कारसन्निभमिवां सन्निभमिभानन इन्दुबालं मुक्ताग्रबिन्दुममलद्युतिमेकदन्तं लम्बोदरं कलचतुर्भुजमादिदेवं ध्यायेन्महागणपतिं मतिसिद्धिकान्तम् अधस्तोत्रम्। ओं गणेशो गणाध्यक्षो गणाराध्यो गणप्रियः गणनाथो गणस्वामी गणेशो गणनायकः गणमूर्तिर्गणपतिर्गणत्राता गणञ्जयः गणपोध गणक्रीडो गणदेवो गणाधिपः गणज्येष्ठो गणश्रेष्ठो गणप्रेष्ठो गणाधिराट् गणराट् गणगोप्ताधा गणाङ्गो गणदैवतम् गणबन्धुर्गणसुहृद्गणाधीशो गणप्रदः गणप्रियसखस्यश्वत् गणप्रियसुहृत् तथा गणप्रियरतो नित्यं गणप्रीतिविवर्धनः गणमण्डलमध्यस्थो गणकेलिपरायणः गणाग्रणीर्गणेशानो गणगीतो गणोत्रयः गण्यो गणहितो गज्जद्गणशीलो गणोद्गतः गणभीतिप्रमथनो गणभीत्यपहारकः गणनार्हो गणप्रौढो गणभर्ता गणप्रभुः गणसेनो गणचरो गणप्राज्ञो गणैकराट् गणाग्रो गणनामा च गणपालनतत्परः गणजिद्गणगर्भस्थो गणप्रवणमानसः गणगर्वपरिहर्ता गणो गणनमस्कृतः गणाच्युताङ्घ्रियुगलो रक्षणकृत् सदा गणध्यातो गणगुरुर्गणप्रणयतत्परः गणागणपरित्राता गणादिहरणोद्गुरः गणसेतुर्गणनुतो गणकेतुर्गणाग्रगः गणहेतुर्गणग्राही गणानुग्रहकारकः गणानुग्रहभूर्गणागणपर्वरप्रदः गणस्तुतो गणप्राणो गणसर्वस्वदायकः गणवल्लभमूर्तिश्च गणभूतिर्गणेशदः गणसौख्यप्रदाता च गणदुःखप्रणाशनः गणप्रथितनामा च गणावेशकरप्रदा गणमान्यो गणख्यातो गणवीतो गणोत्कटः गणपालो गणवरो गणगौरवदायकः गणगर्जितसन्तुष्टो गणस्वच्छन्दकः सदा गणराजो गणश्रीदो गणाभयङ्करः क्षणात् गणमूर्धाभिषिक्तश्च गणसैन्यपुरःसरः गुणातीतो गुणमयो गुणत्रयविभागकृत् गुणी गुणाकृतिधरो गुणशाली गुणप्रियः गुणपूर्णो गुणम्भोधिर्गुणभाग् गुणधूरकः गुणवपुन् गौणशरीरो गुणमण्डितः गुणस्रष्टा गुणेशानो गुणेशोऽध गुणेश्वरः गुणसृष्टजगत्सङ्गो गुणसङ्घो गुणैकराट् गुणप्रवृष्टो गुणभूर्गुणीकृतचराचरः गुणप्रवणसन्तुष्टो गुणहीनपराङ्मुखः गुणैकभूर्गुणश्रेष्ठो गुणज्येष्ठो गुणप्रभुः गुणज्ञो गुणसम्पूज्यो गुणैकसदनं सदा गुणप्रणयवान् गौणप्रकृतिर्गुणभाजनं गुणिप्रणतपादोऽब्जो गुणिगीतो गुणोज्ज्वलः
गुणवान् गुणसम्पन्नो गुणानन्दितमानसः गुणसञ्चारचतुरो गुणसञ्चयसुन्दरः गुणगौरो गुणाधारो गुणसंवृतचेतनः गुणकृद्गुणभृद् नित्यं गुणाग्र्यो गुणपारदृक् गुणप्रचारे गुणयुक् गुणागुणविवेककृत् गुणाकरो गुणकरो प्रवणवर्धनः गुणगूढचरो गौडसर्वसञ्चारचेष्टितः गुणदक्षिणसौहार्दो गुणलक्षणतत्त्ववित् गुणहारी गुणकलो गुणसङ्गः सदा गुणसंस्कृतसंसारो गुणतत्त्वविवेचकः गुणगर्वधरो गौडसुखदुःखोदयो गुणः गुणाधीशो गुणलयो गुणवीक्षणलालसः गुणगौरवदाता च गुणदाता गुणप्रदः गुणकृत् गुणसम्बन्धो गुणभृत् गुणबन्धनः गुणहृद्यो गुणस्थायी गुणदायी गुणोत्कटः गुणचक्रधरो गौडावतारो गुणबान्धवः गुणबन्धुर्गुणप्रज्ञो गुणप्राज्ञो गुणालयः गुणधाता गुणप्राणो गुणगोपो गुणाश्रयः गुणयायी गुणाधायी गुणपो गुणपालकः गुणाहृततनुर्गौणो गुर्वाणो गुणगौरवः गुणवत्पूजितपदो गुणवत्प्रीतिदायकः गुणवद्गीता कीर्तिश्च गुणवद्बद्धसौहृदः गुणवद्वरदो नित्यं गुणवत्प्रतिपालकः गुणवद्गुणसन्तुष्टो गुणभद्रचितस्तवः गुणवद्रक्षणपरो गुणवत्प्रणयप्रियः गुणवच्चक्रसञ्चारो गुणवत्कीर्तिवर्धनः गुणवद्गुणचित्तस्थो गुणवद्गुणरक्षकः गुणवत्पोषणकरो गुणवच्छत्रुसूदनः गुणवत्सिद्धिदाता च गुणवद्गौरवप्रदः गुणवत्प्रवणस्वान्तो गुणवद्गुणभूषणः गुणवत्कुलविद्वेषी विनाशकरणक्षमः गुणस्थितगुणो गजत्प्रलयाम्बुदनिस्वनः गजो गजयुद्धविशारदः गजास्यो गजकर्णोध गजराजो गजाननः गजरूपधरो यूधोद्धुरध्वनिः गजाधीशो गजाधारो गजासुरजयोद्धुरः गजदन्तो गजवरो गजकुम्भो गजध्वनिः गजमायो गजमयो गजश्रीर्गजगर्जितः गजामयहरो नित्यं गजपुष्टिप्रदायकः गजोत्पत्तिर्गजत्राता गजहेतुर्गजाधिपः गजमुख्यो गजकुलप्रवरो गजदैत्यः गजकेतुर्गजाध्यक्षो गजकेशेतुर्गजाकृतिः गजवंजो गजप्राणो गजसेव्यो गजप्रभुः गजमत्तो गजेशानो गजेशो गजपुङ्गवः गजदन्तधरो गुञ्जन्मधुपो गजवेशभृत् गजच्छन्दो गजाग्रस्तो गजयायी गजाजयः गजराट् गजयूधस्थो गजगंजकभञ्जकः गजितोज्झिता दैत्यासुर्गर्जिता गजितत्रातविस्तपः गानज्ञो गानकुशलो गानतत्त्वविवेचकः गानश्लाघी गानरसो गानज्ञानपरायणः गानागमज्ञो न गानाङ्गो गानप्रवणचेतनः गानकृद्गानचतुरो गानविद्याविशारदः गानध्येयो गानगम्यो गानध्यानपरायणः गानभूद्गानशीलश्च गानशाली गतश्रवः गानविज्ञानसम्पन्नो गानश्रवणलालसः गानयत्तो गानमयो गानप्रणयवान् सदा गानध्याता गानबुद्धिर्गानोत्सुकमनः पुनः गानोत्सुको गानभूमिर्गानसीमा गुणोज्ज्वलः गानङ्गज्ञानवान् गानमानवान् गानपेशलः गानवत्प्रणयो गानसमुद्रो गानभूषणः गानसिन्धुर्गानपरो गानप्राणो गणाश्रयः गानैकभूद्गान औरुष्टो
गानैकभूर्गानवृष्णौर्स्थो गानचक्षुर्गानैकधृक् गानमस्तो गानरुचिर्गानविद्गानविप्रियः गानान्तरात्मा गानाढ्यो गानभ्राजत्सवः सदा गानमायो गानधरो गानविद्याविशोदकः गानाहितज्ञो गानेन्द्रो गानलीनो गतिप्रियः गानाधीशो गानलयो गानाधारो गतीश्वरः गानवन्मानदो गानभूतेर्गानैकभूतिमान् गानदानतुतो गानदानविमोहितः गुरुर्गुरोदरसोढेर्गुरुतत्त्वार्थदर्शनः गुरुस्तुतो गुरुगुणो गुरुमायो गुरुप्रियः गुरुकीर्तेर्गुरुभुजो गुरुवत्स गुरुप्रभवा प्रभः गुरुलक्षणसम्पन्नो गुरुद्रोहपराङ्मुखः गुरुविद्यो गुरुप्राणो गुरुबाहुबलोच्छयः गुरुदैत्यप्राणहरो गुरुदैत्यापहारकः गुरुगर्वहरो गुह्यप्रवरो गुरुदर्पः गुरुगौरवदायी च गुरुभीत्यपहारकः गुरुशुण्डो गुरुस्कन्दो गुरुजङ्गो गुरुप्रदः गुरुभालो गुरुगलो गुरुश्रीर्गुरुगर्वनुत् गुरुपीडांसो गुरुप्रणयलालसः गुरुमुख्यो गुरुकुलस्थायी गुरुगुणः सदा गुरुसंशयवेत्ता च गुरुमानप्रदायकः गुरुधर्मसदा राज्यो गुरुधर्मनिकेतनः गुरुदैत्यकुलच्छेत्ता गुरुसैन्यो गुरुद्युतिः गुरुधर्माग्रगण्योधा गुरुधर्मधुरन्धरः गरिष्ठो गुरुसन्तापशमनो गुरुपूजितः गुरुधर्मधरो गौरधर्माधारो गदापः गुरुशास्त्रविचारज्ञो गुरुशास्त्रकृतोद्यमः गुरुशास्त्रार्थनिलयो गुरुशास्त्रालयः सदा गुरुमन्त्रो गुरुश्रेष्ठो गुरुमन्त्रफलप्रदः गुरुश्रीगमनोद्धाव प्रायश्चित्तनिवारकः गुरुसंसारसुखदो गुरुसंसारदुःखवित् गुरुश्लाघापहरो गौरभानुकण्डावतं सभृत् गुरुप्रसन्नमूर्तिश्च गुरुशापविमोचकः गुरुकान्तिर्गुरुमयो गुरुशासनपालकः गुरुतन्त्रो गुरुप्रज्ञो गुरुभो गुरुदैवतं गुरुविक्रमसञ्चारो गुरुविक्रमः गुरुक्रमो गुरुप्रेष्ठो गुरुपाखण्डकण्डकः गुरुगर्जितसम्पूर्णब्रह्माण्डो गुरुगर्जितः गुरुपुत्रप्रियसको गुरुपुत्रभयापः गुरुपुत्रपरित्राता गुरुपुत्रवरप्रदः गुरुपुत्रार्तिशमनो गुरुपुत्राधिनाशनः गुरुपुत्रप्राणदाता गुरुभक्तिपरायणः गुरुविज्ञानविभो गौरभानुवरप्रदः गौरभानुस्तुतो गौरभानुत्रासापहारकः गौरभानुप्रियो गौरभानुर्गौरववर्धनः गौरभानुपरित्राता गौरभानुसकः सदा गौरभानुर्भवं प्रभुर्गौरभानुभीतिप्रणशनः गौरी तेजस्समुत्पन्नो गौरी हृदयनन्दन गौरीस्तनन्धयो गौरी मनोवाञ्छितसिद्धिकृत् गौरो गौरगुणो गौरप्रकाशो गौरभैरवः भैरवः गौरीशनन्दनो गौरीप्रियपुत्रो गदाधरः गौरीवरप्रदो गौरीप्रणयो गौरसत्यभिः गौरीगणेश्वरो गौरीप्रवणो गौरभावनः गौरात्मा गौरकीर्तिश्च गौरभावो गरिष्ठदृक् गौतमी गौतमीनादो गौतमी प्राणवल्लभ गौतमाभीष्टवरदो गौतमाभयदायकः गौतमप्रणयप्रपो गौतमाश्रमदुःखः गौतमी तीरसञ्चारी गौतमी तीर्थनायकः गौतमापत्परिहारो गौतमाधिविनाशनः गोपतिर्गोधनो गोपो गोपालप्रियदर्शरः गोपालो गोगणाधीशो गोकश्मलनिवर्तकः गोसहस्रो गोपवरो गोपगोपीसुकावहः गोवर्धनो गोपगोपो गोपो गोकुलवर्धनः गोचरो गोचराध्यक्षो गोचरप्रीतिवृद्धिकृत् गोमी गोकष्टसम्प्राता गोसन्तापनिवर्तकः गोष्ठो गोष्ठाश्रयो गोष्ठपतिर्गोधनवर्धनः गोष्ठप्रियो गोष्ठवयो गोष्ठामयनिवर्तकः
गोलोको गोलको गोभृद्गो भत्ता गोसुकापगः गोदुग्गो दुग्गणप्रेष्ठो गोदोग्धा गोमयप्रियः गोत्रं गोत्रपतिर्गोत्रप्रभुर्गोत्रभयापहः गोत्रवृद्धिकरो गोत्रप्रियो गोत्रार्तिनाशनः गोत्रोद्धारपरो गोत्रप्रवरो गोत्रदैवतं गोत्रविख्यातनामा च गोत्रे गोत्रप्रपालकः गोत्रसेतुर्गोत्रकेतुर्गोत्रहेतुर्गतं क्लमः गोत्रत्राणकरो गोत्रपतिर्गोत्रेश पूजितः गोत्रभिद्गोत्रभित्थात्प्राता गोत्रभिद्वरदायकः गोत्रभित्पूजितपदो गोत्रभित् शत्रुसूदनः गोत्रभित्प्रीतिदो नित्यं गोत्रभिद्गोत्रपालकः गोत्रभिद्गीतचरितो गोत्रभिद्राज्यरक्षकः गोत्रभिज्जयदायी च गोत्रभित्प्रणयः सदा गोत्रभिद्भयसंवेद्धा संवेद्धा गोत्रभिन्मानदायकः गोत्रभिद्गोपनपरो गोत्रभित्सैन्यनायकः गोत्राधिपप्रियो गोत्रपुत्रे पुत्रो गिरिप्रियः ग्रन्थज्ञो ग्रन्थकृद्ग्रन्थ ग्रन्थेभिद्ग्रन्थविघ्नः ग्रन्थादिर्ग्रन्थसञ्चारो ग्रन्थश्रवणलोलुपः ग्रन्थादीनक्रियो ग्रन्थप्रियो ग्रन्थार्थतत्त्ववित् ग्रन्थसंशयसच्छेदी ग्रन्थवक्ता ग्रहाग्रणी ग्रन्थगीतगुणो ग्रन्थगीतो ग्रन्थादिपूजितः ग्रन्थारम्भस्तुतो ग्रन्थग्राही ग्रन्थार्धपारदृक् ग्रन्थविज्ञानो ग्रन्थसन्दर्भशोधकः ग्रन्थकृत्पूजितो ग्रन्थकरो ग्रन्थपरायणः ग्रन्थपारायणपरो ग्रन्थसन्देहभञ्जकः ग्रन्थकृद्वरदाता च ग्रन्थकृद्वन्दितः सदा ग्रन्थानुरक्तो ग्रन्थज्ञो ग्रन्थानुग्रहदायकः ग्रन्थान्तरात्मा ग्रन्थार्थपण्डितो ग्रन्थहृदः ग्रन्थपारङ्गमो ग्रन्थगुणविद्ग्रन्थविग्रहः ग्रन्थसेतुर्ग्रन्थकेतुर्ग्रन्थकेतुर्ग्रहाग्रगः ग्रन्थपूज्यो ग्रन्थगेयो ग्रन्थग्रथनलालसः ग्रन्थभूमिर्ग्रहः श्रेष्ठो ग्रहकेतुर्ग्रहाश्रयः ग्रन्थकारो ग्रन्थकारमान्यो ग्रन्थप्रसारकः ग्रन्थश्रमज्ञो ग्रन्थाङ्गो ग्रन्थभ्रमनिवारकः ग्रन्थप्रवणसर्वाङ्गो ग्रन्थप्रणयतत्परः गीतं गीतगुणो गीतगीतेर्गीतविशारदः गीतस्फीतयशा गीतप्रणयो गीतचञ्चुरः गीतप्रसन्नो गीतात्मा गीतलोलो गतलोलो गतस्पृहः गीताश्रयो गीतभयो गीततत्त्वार्थकोविद गीतसंशयसङ्क्षेप्ता गीतसङ्गीतनाशे सङ्गीतशासनः गीतार्थज्ञो गीततत्त्वो गीतातत्त्वं गीताश्रयः गीतासारोध गीताकृद्विघ्ननाशनः गीतासक्तो गीतलीनो गीताविगतसञ्ज्वरः गीतैकदृग्गीतभूतिर्गीतप्रीतो गतालसः गीतवाद्यपटुर्गीता प्रभुर्गीतार्धतत्त्ववित् गीता गीतविवेकज्ञो गीता प्रवणचेतनः गतभिर्गतविद्वेषो गतसंसारबन्धनः गतमायो गतत्रासो गतदुःखो गतज्वरः गतासुहृद्गतज्ञानो गतदुष्टाशयो गतः गतातिर्गतसङ्कल्पो गतदुस्ताविचेष्टितः गताहङ्कारसञ्चारो गतदर्पो गताहितः गतविघ्नो गतभयो गतनिवारकः गतव्यदो गतापायो गतदोषो गते परः गतसर्वविकारोध गतगञ्जितकुञ्जरः गतकम्पितभूपृष्ठो गतरुग्गतकल्मषः गतदैन्यो गतस्तैन्यो गतमानो गतश्रमः गतक्रोधो गतग्लानिर्गतं म्लानो गतभ्रमः गताभावो गतभवो गततत्त्वार्थसंशयः गयासुरशिरश्छेत्रा गयच्छेत्तशिरच्छेता गयासुरवरप्रदः गयावासो गयानाथो गयावासि नमस्कृतः
गया तीर्थफलाध्यक्षो गया यात्राफलप्रदः गयामयो गया क्षेत्रं गया क्षेत्रनिवासकृत् गया वासिस्तुतो गयान्मधुव्रतलसत्कटः गायको गायकवरो गायके सबलप्रदः गायकप्रणयी गाता गायकाभयदायकः गायकप्रवणस्वान्तो गायकः प्रथमः सदा गायकोद्गीतसम्प्रीतो गायकोत्कटविग्रहः गानगेयो गायकेशो गायकान्तरसञ्चरः गायकप्रेतशश्वद्गायकाधीनविग्रहः गेयो गेयगुणो गेयचरितो गेयतत्त्ववित् गायकत्रासः ग्रन्थो ग्रन्थतत्त्वविवेचकः गाढानुरागो गाढाङ्गो गाढा गङ्गाजलोद्वहम् गाढावगाढजलधिर्गाढप्रज्ञो गतामयः गाढप्रत्यद्धिसंयोध गाढानुग्रहतत्परः गाढश्रेष्ठरसाविज्ञो गाढनिवृत्तिसाधकः गङ्गाधरे सवरदो गङ्गाधरवयापहः गङ्गाधरगुरुर्गङ्गाधर गङ्गाधरज्ञातपदः तथा गङ्गाधरसुतो गङ्गाधराराध्यो गतस्मयः गङ्गाधरप्रियो गङ्गाधरो गङ्गाम्बुसुदन् सुन्दरः गङ्गाजलरसास्वाद चतुरो गाङ्गतीरयः गङ्गाजलप्रणयवान् गङ्गातीरविहारकृत् गङ्गाप्रियो जलावगाहनपरः सदा गन्धमादनसंवासो गन्धमादनकेलिकृत् गन्धानुलिप्तसर्वाङ्गो गन्धलुब्धमधुव्रतः गन्धो गन्धर्वराजोध गन्धर्वप्रियकृ सदा गन्धर्वविद्यातत्त्वज्ञो गन्धर्वप्रीतिवर्धनः गकारबीजनिलयो गकारो गर्विगर्वधूर्त गन्धर्वगणसंसेव्यो गन्धर्ववरदायकः गन्धर्वो गन्धमातङ्गो गन्धर्वकुलदैवतं गन्धर्वगर्वसंक्षिप्ता गन्धर्ववरदर्पः गन्धर्वप्रवणस्वान्तो गन्धर्वगणसंस्कृतः गन्धर्वार्चितपादाब्जो गन्धर्वभयहारकः गन्धर्वाभयदः शश्वत् गन्धर्वप्रतिपालकः गन्धर्वगीतचरितो गन्धर्वप्रणयोत्सुकः गन्धर्वगानश्रवणप्रणयी गर्वभञ्जनः गन्धर्वत्राणसन्नद्धो गन्धर्वसमरक्षकः गन्धर्वश्रीभिराराध्यो गानं गानपटुस्तदा गच्छो गच्छवतिर्गच्छ नायको गच्छ गर्वः गच्छ राधोद गच्छेशो गच्छ राजनमस्कृतः गच्छ प्रियो गच्छ गुरुर्गच्छत्राणकृतोद्यमः गच्छ प्रभुर्गच्छ चरो गच्छ प्रियकृतो कृतोद्यमः गच्छ गीतगुणो गच्छ मर्यादा प्रतिपालकः गच्छ दाता गच्छ भर्ता गच्छ वन्द्यो गुरोर्गुरुः गृत्सो गृत्समदो गृत्स मदाभिस्तवरप्रदः गीर्वाणगीतचरितो गीर्वाणगणसंवितः गीर्वाणवरदाता च गीर्वाणभयनाशकृत् गीर्वाणगुणसङ्गीतो गीर्वाणारातिसूदनः गीर्वाणधाम गीर्वाणगोप्ता गीर्वाणगर्वहृत् गीर्वाणातिहरो नित्यं गीर्वाणवरदायकः गीर्वाणशरणं गीतानामा गीर्वाणसुन्दरः गीर्वाणप्राणदो गन्ता गीर्वाणनीकरक्षकः यो गुहे गुहेह पूरको गन्धमत्तो गीर्वाणपुष्टिदः गीर्वाणप्रयतात्राता शीतगोत्रो गताहितः गीर्वाणसेवितपदो गीर्वाणप्रयतो गलत् गीर्वाणगोत्रप्रवरो गीर्वाणफलदायकः गीर्वाणप्रियकर्ता च गीर्वाणागमसारवित् गीर्वाणागमसम्पत्तिर्गीर्वाणव्यसनापः गीर्वाणप्रणयो गीता ग्रहणोत्सुकमानसः गीर्वाणभ्रमाचेर्संवेत्ता गीर्वाणगुरुपूजितः ग्रहो ग्रहपतिर्ग्राहो ग्रहपीडाप्रणाशनः ग्रहस्तुतो ग्रहाध्यक्षो ग्रहेशो ग्रहदैवतं ग्रहकृद्ग्रहभर्ता च ग्रहेशानो ग्रहेश्वरः ग्रहाराज्यो ग्रहत्राता ग्रहभोक्ता ग्रहोत्कटः ग्रहगीतगुणो ग्रन्थः प्रणेता ग्रहवन्दितः गवी गवीश्वरो गर्वी गर्विष्ठो गर्वी गर्वः गवां प्रियो गवां नाथो गवीशानो गवां पतिः गव्यप्रियो गवां गोप्ता गविसम्पत्तिसाधकः गविरक्षणसन्नद्धो
तवाम्बयहरहक्षणात् गविगर्वहरो गोदो गोप्रदो गोजयप्रदः गजायुतबलो गण्डगुञ्जन्मत्तमधुव्रतः गण्डस्थल लसद्दान यलन्मत्तालिमण्डितः गुडो गुडप्रियो गुण्डगलद्दालो गुडाचलः गुडाकेशो गुडाकेशसहायो गुडलड्डुभुक् गुडभुग्गुणभुग्गणयो गुणाकेशवरप्रदः गुणाकेशितपद गुणाकेशाच्युतपदो गुडाकेशसखः सदा गदाधराच्युतपदो गदाधरवरप्रदः गदायुधो गदापाणिर्गदायुद्धविशारदः गदः गददर्पघ्नो गदगर्वप्रणाशनः गदग्रस्तपरित्राता गदाडम्बरखण्डकः गुहो गुहाग्रजो गुप्तो गुहाशायी गुहाशयः गुहप्रीतिकरो गूढो गूढगुल्पो गुणैकदृक् गिर्गीष्पतिर्गिरीशानो गीर्देवी गीतसद्गुणः गीर्देवो गीप्रियो गीर्भूर्गीरात्मा गीप्रियङ्करः गीर्भूमिर्गीरसंज्ञोध गीप्रसन्नो गिरीश्वरः गिरीशजो गिरिशायी गिरौशायी गिरिराजसुखावः गिरिराजार्जितपदो गिरिराजनमस्कृतः गिरिराजगुहाविष्टो गिरिराजाभयप्रदः गिरिराजेशवरदो गिरिराजप्रपालकः गिरिराजसुतासूनो गिरिराजजयप्रदः गिरिव्रजवनस्थायी गिरिव्रजचरः सदा गर्गो गर्गप्रियो गर्गदेहो गर्गनमस्कृतः गर्गभीतिहरो गर्गवरदो गर्गसंस्तुतः गर्गगीतप्रसन्नात्मा गर्गानन्दकरः सदा गर्गप्रियो गर्गमानप्रदो गर्गारि पञ्चकः गर्गवर्गपरित्राता गर्गसिद्धिप्रदायकः गर्गग्लानिहरो गर्गभ्रमावृद्गर्गसङ्गतः गर्गाचार्यो गर्गमुनिर्गर्गसम्मानभाजनः गम्भीरो गणितप्रज्ञो गणितागमसारवित् गणको गणकाश्लाघ्यो गणकप्रणयोत्सुकः गणकप्रवणस्वान्तो गणितो गणितागमः गद्यं गद्यमयो गद्यपद्यविद्याविशारदः गललग्नमहानागो गलदच्यर्गलसन्मदः गलत्कुष्टि यथा हन्ता गलत्कुष्टि सुखप्रदः गम्भीरनाभिर्गम्भीरस्वरो गम्भीरलोचनः गम्भीरगुणसम्पन्नो गम्भीरगतिशोभनः गर्भप्रदो गर्भरूपो गर्भापद्निवारकः गर्भागमनसन्नासो गर्भदो गर्भशोकनु गर्भत्राता गर्भगोप्ता गर्भपुष्टिकरः सदा गर्भाश्रयो गर्भवामयो गर्भामयनिवारकः गर्भाधारो गर्भधरो गर्भसन्तोषसाधकः गर्भगौरवसन्धानं गर्भवर्गहृत् गरीयान् गर्वनुद्गर्वमध्ये गरदमर्दकः गुरुसन्तापशमनो गुरुराज्यसुखप्रदः इति गणेशगकारसहस्रनामस्तोत्रं सम्पूर्णम्। ॐ गं गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गं गणपतये नमः। ॐ गं गं गणपतये नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वर वरद सर्वजनन्येव शमानय स्वाहा। ॐ गं गं गणपतये नमः। लोकाः समस्ताः सुखिनो भवन्तु। लोकाः समस्ताः सुखिनो भवन्तु। लोकाः समस्ताः सुखिनो भवन्तु। ओम शांति शांति शांति। स्वस्ति।